श्रीगुरुभ्यो नमः। हरिः ओं श्री गणेशाय नमः। श्रीमात्रे नमः। ओं कन्दर्पविद्यायै नमः। श्रीमद्देवी भागवत महापुराण மூலபாராயணம் ஸ்கந்தம் 4 அத்தியாயம் 20 வசுதேவர் வரலாறு முதல் ओं नमः चण्डिकायै व्यासोवाच शृणु भारत वक्ष्यामि भारावतरणं तथा कुरुक्षेत्रे प्रभासे च क्षपितं योगमायया यदुवंशे समुत्पत्तिः विष्णोरमिततेजसः भृगुशापप्रदापेन महामायाबलेन च क्षितिभारसमुत्तार निमित्तमिति मे मतिः मायया विहितो योगो विष्णो जन्मधरातले किं चित्रं नृपदेवी सा ब्रह्मा विष्णुस्वरानपि नर्तयक्य निजं माया त्रिगुणानपरान् किमु। गर्भवासोद्भवं दुःखं विन्मुत्रस्नायुः संयुतं विष्णोरबाधितं सम्यक् यया विगतलीलया पुरा रामावतारेऽपि निर्जरवानराकृताः विदितं ते यथा विष्णुः दुःखपाशेन मोहितः अहं ममेति पाशेन सुदृढेन नराधिपयोगिनो मुक्तसङ्घाश्च भुक्तिकामा मुमुक्षवः तामेव समुपासन्ते देवीं विश्वेश्वरीं शिवां यद्भक्तिलेशलेशां शलेशलेशाल वांशकं लब्ध्वा मुक्तो भवेज्जन्तुस्तां न सेवेत को जनः। विद्यया मुच्यते जन्तुः बध्यते विद्यया पुनः ब्रह्मा विष्णुश्च रुद्रश्च सर्वे तस्यावशानुगाः अवतारा सर्वे एव यन्त्रिता इव धामपि कदाचिच्च सुखं भुङ्क्ते वैकुण्ठे क्षीरसागरे कदाचित् कुरुते युद्धं दानवैर्बलवत्तरैः हरिः कदाचित् यज्ञान् वै विततान् प्रकरोति च कदाचिच्च तपस्तीव्रं तीर्थे चरति सुव्रत कदाचित् चयने शेते योगनिद्रामुपाश्रितः न स्वतन्त्रः कदाचिच्च भगवान् मधुसूदनः तथा ब्रह्मा तथा रुद्रः तथेन्द्रो वरुण सर्वे अम्बावशगा नित्यं पाञ्चालीव नरस्य च नसि प्रोता यत्ता गावो विचरन्ति वशानुगाः तथैव देवता सर्वाः कालपाशनियन्त्रिताः हर्षशोकादयो भावा निद्रातन्ध्रालसादयः सर्वेषां सर्वदा राजन् देहिनां देहसंश्रिताः अमरा निर्जरा प्रोक्ता देवाच ग्रन्थकारकैः अभिधानतच्छार्ततो न थे नूनं तादृशा क्वचित् उत्पत्तिस्थितिज्ञा शाख्या भावा येषां निरन्तरम् जलजानां च कीटानां मशकानां तथा पुनः उपमा न कथं चैषाम् आयुषोऽन्ते मरा स्मृताः ततो वर्षायुषश्चापि शतवर्षायुषस्तथा मनुष्या ह्यमरा देवाः तस्मात् ब्रह्मा परस्मृतः रुद्रस्तथा विष्णुक्रमशश्च भवन्ति हि नश्यन्ति क्रमशश्चैव वर्धन्ति चोत्तरोत्तरं नूनं देहवतो नाशो मृतस्योद्भक्तिरेव च चक्रवत् प्रमणं राजन् सर्वेषां नात्र संशयः मोहजालावृतो जन्तुः मुच्यते न कदाचन मायायां विद्यमानायां मोहजालं न नश्यति उत्पित्सुकाल
निमित्तं यस्तु यन्नाशे स घातयति तं नृप नान्यथा तद्भवेन्नूनं विधिना निर्मितं तु यत् जन्म मृत्युजरा व्याधि दुःखं वा सुखमेव वा तत्तथैव भवेत् कामं नान्यतेह विनिर्णयः सर्वेषां सुखदौ देवो प्रत्यक्षो शशिभास्करो न नश्यति तयोभिपीठा क्वचित् तद्वैरिसम्भवा भास्करस्य सुतो मन्दः क्षयी चन्द्रकलङ्गवान् पश्य राजन् विदेसूत्रं दुर्वारं महतामपि वेदकर्ता जगत्स्रष्टा बुद्धितस्तु चतुर्मुखः सोऽपि विक्लवतां प्राप्तो दृष्ट्वा पुत्रीं सरस्वतीं स्वशिवस्यापि मृता कामाग्निदग्धदेहस्तु कालिन्द्यां पतितः शिवः सापि श्यामजला जाता तन्निदाघवशान्नृप कामार्तो रममाणस्तु नग्नसोऽपि भृगोर्वनं गतप्राप्तोत भृगुणा सप्तकामादुरो वृषं पतद्वद्वैव ते लिङ्गं निर्लज्जेति वृषं किल बभौ सामृतवां विञ्च धानवै निर्मितां मुदे इन्द्रोऽपि च वृषो भूत्वा वाहनत्वं कथक्षितौ आद्यस्य सर्वलोकस्य विष्णोरेव विवेकिनः सर्वज्ञत्वं गतं कुत्र प्रभुशक्ति कुतो गता यद्धेम मृगविज्ञानं न ज्ञातं हरिणा किल यो पृच्छत्पादपान्मूढः क्व गता जनकात्मजा पक्षिता वा हृता केन रुदन्नुच्चतरं ततः लक्ष्मणाहं मरिष्यामि कान्ताविरहदुःखितः त्वं चापि मम दुःखेन मरिष्यसि वनेनुज यावयोर्मरणं ज्ञात्वा माता मम मरिष्यति शत्रुघ्नोऽप्यति दुःखार्तः कथं जीवितुमर्हति सुमित्रा जीवितं जह्यात् पुत्रव्यसनकर्षितात् पूर्णकामात् कैकेयी भवेत् पुत्रसमन्विता हासीते क्व कदासि त्वं मां विहाय स्मरादादुरतुरा येहि मृगवशावाक्षि मां जीवय कृशोदरि किं करोमि क्व गच्छामि त्वदन्तदि एवं विलपता तेन रामेणामित तेजसा वने वने च प्रमथ नेक्षित जनकात्मजा शरण्य सर्वलोकानां राम कमललोचनः शरणं वानराणां स गतो माया विमोहितः साहाय्यान् वानरान् कृत्वा बबन्ध वरुणालयं जगान रावणं वीरं कुम्भकर्णं महोदरम् आनीय च ततः सीतां रामो दिव्यमकारयत् सर्वज्ञोऽपि हृतां मत्वा रावणेन दुरात्मना किं ब्रवीमि महाराज योगमाया बलं महत् यया विश्वमिदं सर्वं प्रमेदं प्रमिते किल एवं नानावतारेऽत्र विष्णुशापवशं गतः करोति विविधाश्चेष्टा दैवादीन सद् तवाहं कथयिष्यामि कृष्णस्यापि विचेष्टितं प्रभवं मानुषे लोके देवकार्यार्थसिद्धये कालिन्दी पुलिने रम्ये ह्यासीन् मधुवनं पुरा लवणो मधुपुत्रस्तु तत्रासीद्धानवो बली द्विजानां दुःखतपापो वरदानेन गर्वितः निहतोऽसौ महाभाग लक्ष्मणस्यानुजेन वै शत्रुघ्नेनाथ सङ्ग्रामे तं निहत्य मदोत्कटं वसिता मथुरा नाम पुरी परमशोभना स तत्र पुष्कराक्षौ द्वौ पुत्रौ शत्रुनिषूदनः निवेश्य राज्ये मतिमान् काले प्राप्ते दिवं गतः सूर्यवंशक्षये तां तु यादवा प्रतिबेदिरे मथुरां मुक्तिदां राज्य शूरसेनाभितसूरः तत्रापोन्मेदिनीपति मातुराञ्चूरसेनां च बुभुजे विषयान् नृप तत्रोत्पन्नः कश्यपांशः शापाच्च वरुणस्य वै वसुदेवोऽति विख्याताः शूरसेनसुतस्तदा वैश्ववृत्तिरतः सोऽभून् मृते पितरि माधवः उग्रसेनो बभूवत कंसस्तस्यात्मजो महान् अतिथिर्देवकी जाता देवकस्य सुता तदा शापाद्वै वरुणस्यात् कैश्यपानुकथा किल दत्ता सा वसुदेवाय देवकेन महात्मना विवाहे रचिते तत्र वागभूद्गगने तदा कंस महा
तच्छ्रुत्वा वचनं कंसो विस्मितो भून्महाबलः देववाचं दूतां मध्वा सत्यां चिन्तामवापसः किं करोमीति संचिन्त्य विमर्शमकरोत्तदा निहत्यैनां न मे मृत्युः भवेदत्यैव सत्वरम् उपायो नान्यथा चास्मिन् कार्ये मृत्युभयावहे इयं पितृष्वसा पूज्य कथं हन्मीत्य चिन्तयत् पुनर्विचारयामास मरणं मेत्स्ययोः स्वसा पापेनापि प्रकर्तव्या देहरक्षा विपक्षिता प्रायश्चित्तेन पापस्य शुद्धेर्भवति सर्वदा प्राणरक्षा प्रकर्तव्या बुधैरप्येन सा तथा कोशात् खड्गमुपाकृष्य हन्त कामो दुराशयः पश्यतां सर्वलोकानां नवोढां तां चकर्षः हन्यमानां च तां दृष्ट्वा हाहाकारो महानभूत् वसुदेवानुगावीर युद्धायोध्यतकार्मुकाः मुञ्चेति प्रोचुस्तं ते तदाद्भुतसाहसाः कृपया मोचयामासुः देवकीं देवमातरं तद्युद्धं भवद्घोरं वीराणां च परस्परं वसुदेवसहायानां कंसेन च महात्मना वर्तमाने तथा युद्धे दारुणे लोमहर्षणे कंसं निवारयामासुः वृद्धाये यदुसत्तमाः पितृष्वसेयं ते वीरपूजनीया च पालिशा न हन्त स्त्रीहत्या दुःसहा वीर कीर्तिग्नि पापकृत्तमा भूतभाषितमात्रेण न कर्तव्या विजानता अन्तर्हितेन केनापि शत्रुणा तव चास्य वा उदितेदि कुतो न स्यात् वाकनर्तकरी विभो यशसस्ते विकादाय वसुदेवगृहस्य च हरिणा रचिता वाणी गुणमाया विदा नृप बिभेषि वीरस्त्वं भूत्वा भूतभाषितभाषया यशोमूलविघातार्थ उपायस्त्रवरिणा कृतः पितृष्वसा न हन्तव्या विवाहसमये पुनः भवितव्यं महाराज भवे च कथमन्यता एवं तैर्बोध्यमानोऽसौ निवृत्तो कंस सत्यं ब्रवीम्यत्य सत्याधारं जगत्त्रयं दास्यामि देवकी पुत्रान् उत्पन्नां स्तव सर्वशः जातं सुतं तुभ्यं न दास्यामि यदि प्रभो कुम्भीभागे तथा घोरे पतन्तु मम पूर्वजाः श्रुत्वा तवचनं सत्यं पौरवाये पुरस्थिताः ऊचुस्ते त्वरिता कंसं साधु पुनः न मिथ्या भाषते क्वापि वसुदेवो महामनः केशं मुञ्च महाभाग स्त्रीहत्यापातकं तथा व्यासोवाच एवं प्रबोधितः कंसो यदुवृद्धैर्महात्मभिः क्रोधं त्यक्त्वा स्थितस्तत्र सत्यवाक्यानुमोदितः ततो दुन्दुभयो नेतुः वादित्राणि च सस्वनुः जयशब्दस्तु सर्वेषाम् उत्पन्नस्तत्र संसति प्रसाद्य कंसं प्रतिमोच्य देवकीं महायशासुरसुतस्तदानीं जगामगेहं स्वजनानुवृत्तो नवोढ्यावीतपयस्तरस्वी इति श्रीमद्देवी भागवतमहापुराणे अष्टादशसाहस्र्यां संहितायां चतुर्थस्कन्धे कृष्णावतारकथोपक्रमवर्णनं नाम विंशोऽध्यायः। ओम श्री जगदम्बार्पणमस्तु।